ॐ श्री गणेशाय नमः। अथ श्री शिवगौरी स्तोत्र। श्रीपाशपुष्पशरपुण्ड्रचापके करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचतपञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितिशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यवक्ष्यकोव्या दरुणाभः परमेश्वरे सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य दृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिताकुञ्चितवामपादं समञ्चिताहीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसमलोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बर भसमोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेद्देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीशिवमानसपूजास्तोत्रम्। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनम् जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृतकल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानां युतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम्
ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकालहलकलान् गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणाः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्स्यमश्व। जय जय करुणाब्धे श्री महादेव शंभो। श्री शिवरक्षा स्तोत्र। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुभ छन्दः श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण। क्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं
बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितिशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यवक्ष्यकोव्या दरुणाभः परमेश्वरे सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य दृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिताहीन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसमलोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बर भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेद्देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीशिवमानसपूजास्तोत्रम् रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनम् जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृतकल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानां युतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकालहलकलान् गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणाः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत्स्यमश्व
जय जय करुणाब्धे श्री महादेव शंभो। श्री शिवरक्षा स्तोत्र। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुभ छन्दः श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण। क्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं। माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितिशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान्। अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यवक्ष्यकोव्या दरुणाभः परमेश्वरे सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य
दृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसमलोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बर भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेद्देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीशिवमानसपूजास्तोत्रम् रतनेः कल्पितमासनं हिमजलेः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृतकल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानां युतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकालहलकलान् गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरा प्राणाः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत्स्यमश्व जय जय करुणाब्धे श्रीमहादेव शम्भो। श्रीशिवरक्षास्तोत्रम् ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्यऋषिः श्रीसदाशिवो देवता अनुष्टुप्छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण क्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु
कन्धरांशितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथादिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चतपञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पसृणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितिशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यवक्ष्यकोव्या दरुणाभः परमेश्वरे सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य दृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसमलोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव
मवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीशिवमानसपूजास्तोत्रम् रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनम् जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृतकल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानां युतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकालहलकलान् गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्स्यमश्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। श्रीशिवरक्षास्तोत्रम्। ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवो देवता अनुष्टुप् श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण। क्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः
भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् सृणिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चतपञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिकादुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितिशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यवक्ष्यकोव्या दरुणाभः परमेश्वरे सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य दृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानेः अनुरक्तां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसमलोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बर भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेद्देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीशिवमानसपूजास्तोत्रम् रतनैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृतकल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं
शाकानां युतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकालहलकलान् गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनं। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्स्यमश्व। जय जय करुणाब्धे श्री महादेव शंभो। श्री शिवरक्षा स्तोत्र। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुभ छन्दः श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषण। क्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां क्षितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां। ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये। उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंचशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं।
माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितिशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्ष्यवक्ष्यकोव्या दरुणाभः परमेश्वरे सहायः। रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य दृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसमलोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बर भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेद्देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीशिवमानसपूजास्तोत्रम् रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनम् जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृतकल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानां युतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकालहलकलागीतं च नृत्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं
विहितमविहितं वा सर्वमेतत्स्यमश्व। जय जय करुणाब्धे श्री महादेव शंभो। श्री शिवरक्षा स्तोत्र। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुभ छन्दः श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषण। क्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्।